योगाः समं चतुर्भुजं वन्दे केयोर्मुकुटोज्ज्वलम् वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। शशी पातु शिरोदेशं बालं पातु कलानिधिः। चक्षुषी चन्द्रमाः पातु श्रुति पातु निशापतिः। प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवाः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणाः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादौ विदुः सदा। सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपोः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं। यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्।